ओम श्री गणेशाय नमः। अथ श्री शनैश्चरस्तवराजः ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति क्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं शौरिर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभोगराज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टोरुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमीपुष्पप्रियः श्यामास्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां शौरेश्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति क्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु
सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभोगराज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टोरुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमीपुष्पप्रियः श्यामास्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति क्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः
कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मंदो मंदगतिः खंजो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभोगराज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमीपुष्पप्रियः श्यामास्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति क्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतोरविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मंदो मंदगतिः खंजो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशी मरुत्कुबेरश्च
ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभोगराज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टोरुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमीपुष्पप्रियः श्यामास्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति क्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतोरविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं शौरिर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभोगराज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टोरुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः
कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमीपुष्पप्रियः श्यामास्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति क्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभोगराज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टोरुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमीपुष्पप्रियः श्यामास्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः
पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति क्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं शौरिर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभोगराज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टोरुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमीपुष्पप्रियः श्यामास्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां शौरेश्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति
घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शरीरमे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं शौर्यैर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभोगराज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टोरुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमीपुष्पप्रियः श्यामास्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां शौरेश्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शरीरमे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं शौर्यैर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः
शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठ निभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभोगराज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमीपुष्पप्रियः श्यामास्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति क्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतोरविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो
भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशीमरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभोगराज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टोरुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमीपुष्पप्रियः श्यामास्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति क्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतोरविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशीमरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभोगराज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टोरुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो
नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमीपुष्पप्रियः श्यामास्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति क्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभोगराज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टोरुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमीपुष्पप्रियः श्यामास्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः
सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभोगराज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमीपुष्पप्रियः श्यामास्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं
शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति क्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं शौरिर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभोगराज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टोरुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमीपुष्पप्रियः श्यामास्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां शौरेश्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति क्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं शौरिर्नाम बलैर्युतां
सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निरमांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभोगराज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टोरुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमीपुष्पप्रियः श्यामास्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे